Om Shri Gurubhyo Namaha. Isha, start. ॐ श्रीगुरुभ्यो नमः। अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुना क्लैब्यं मास्मगमः पार्थ नैतत्त्वत्युपपद्यते सूत्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदना गुरुन् हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्षमपि लोके हत्वार्थकामांस्तु गुरुनिहैव पुञ्जीय भोगान् वृत्तिरप्रदिग्धान् न चैतत्त्वमः कतरन्नो गरीयः यद्वा जयेमा यदि वा नु जयेयुः यानेव हत्वा न जिजीविषामः देव स्थिता प्रमुखे धातराष्ट्राः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यानिश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम्। Nahi. न हि प्रपश्यामि ममापनुद्यात यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपट्टमृतं राज्यं सुराणामपि चाधिपत्यम्। Sanjaya. संजय उवाच एवमुक्त्वा हृषीकेश गुडाकेश परन्तपः न योत्स्य इति गोविन्दम् Uktva. स्वतूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत Senayoru. सेनयोरुभयोर्मध्ये Vishidanta. विषीदन्तमिदं वचः। Very good. Want to say more or this much practiced? Very good.